इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमतांवरः। अनिवर्ती इति न निवर्तते इति अनिवर्ती धर्ममार्गात् कदापि न निवर्तते भगवान् इति अनिवर्ती नि उपसर्गपूर्वक वृतधातोः निनि प्रत्ययः निवर्ती इति लभ्यते। ततः परं नञ्समासं कृत्वा अनिवर्ती इति क्रियते। अनिवर्तिने नमः इति प्रयोक्तव्यम्। निवृत्तात्मा इति तदनन्तरम् अत्रापि पूर्ववदेव नि इत्युपसर्गपूर्वकात् वृतधातोः कतप्रत्यये निवृत्तः इति शब्दः यः सर्वेभ्यः संगेभ्यः बहिस्तिष्ठति संगान् परित्यज्य तिष्ठति सः निवृत्तः इत्युच्यते। निवृत्तः आत्मा यस्य सः निवृत्तात्मा निवृत्तस्वरूपः नित्यमुक्तस्वरूपः इत्यभिप्रायेण भगवान् स्तूयते निवृत्तात्मा इति। निवृत्तात्मने नमः। संक्षेप्ता इति तदनन्तरं संहारकाले प्रलयकाले जगत् सर्वं संहृत्य संक्षिप्य संक्षेपं कृत्वा सूक्ष्मं कृत्वा स्वस्मिन् अवस्थापयति भगवान् इति संक्षेप्ता। तम् इति उपसर्गपूर्वक क्षिपधातोः तृच् प्रत्यये कृते संक्षेप्ता इति शब्दो भवति। संक्षेप्त्रे नमः इति। क्षेमकृत् इति ततः परं क्षेमं करोति इति क्षेमकृत् तावदेव। क्षेमो नाम रक्षा इत्यर्थः। क्षिनिवासे इति धातोः मन् प्रत्यये क्षेम इति भवति। प्राप्तस्य परिरक्षा इत्यर्थः। प्राप्तस्य परिरक्षणं क्षेमः इत्युच्यते। तं क्षेमं करोति। तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् इति भगवदुक्तेः। तथा च क्षेमं करोति इति क्षेमकृत् कृञ्धातोः क्विबन्तशब्दः अयं क्षेमकृते नमः। शिवः इति तदनन्तरं शिवशब्दस्य मङ्गलम् इत्यर्थः। पावयति स्तुतिमात्रेण पावयति परिपावनं करोति इति शिवः। शीङ् धातोः वप्रत्ययः शिवः इति शब्दो भवति। शीङ् धातोः वप्रत्ययं कृत्वा शिवशब्दः सम्पादनीयः। शिवाय नमः। भगवतः परमेश्वरस्य प्रसिद्धम् इदं नाम नारायणे प्रयुज्य शिव विष्णादि देवताविशेषाणाम् ऐक्यं परमार्थदृष्ट्या ऐक्यम् अत्र सूचितं भवति इति ध्येयम्। श्रीवत्सवक्षाः इति। श्रीवत्सः वक्षसि यस्य सः श्रीवत्सवक्षाः इदं तु प्रसिद्धं। तत्र श्रीवत्साख्यः श्वेतरोमावर्तः भगवतः वक्षसि वर्तते इति। श्रीयुक्तः वत्सः श्रीवत्सः इति तत्र विग्रहो वक्तव्यः। वक्षरोषे इति धातोः असुन् प्रत्यये वक्षः इति शब्दः। वक्षः वक्षसि वक्षांसि इति। श्रीवत्साख्यं वक्षः श्रीवत्साख्यः पदार्थः वक्षसि यस्य वर्तते सः श्रीवत्सवक्षाः इति। श्रीवत्सवक्षसे नमः। तदनन्तरं श्रीवासः। श्रीः इति शब्दः सर्वत्र एकरूपः भवति अनुवर्तते। श्रीञ्यधातोः क्विट् प्रत्यये श्रीः इति शब्दो भवति। वसधातोः अधिकरणार्थे घञ् प्रत्यये वासः इति शब्दो भवति। श्रियः वासः श्रीवासः तावदेव। या श्रीदेवी वर्तते श्रीः लक्ष्मीः तस्याः वासः यस्मिन् भवति भगवतः वक्षस्थले भवति इति पुराणकथासु प्रसिद्धं। तदनुसारेण श्रीवासः। श्रीवासाय नमः। श्रीपतिः। श्रीशब्देन पूर्वदेव पराशक्तिः स्वीक्रियते। अमृतमथनकाले सुरान्
परित्यज्य सर्वान् देवान् परित्यज्य लक्ष्म्या भगवान् नारायणः वृतः स्वीकृतः स्वपतित्वेन सुरान् सर्वान् देवान् परित्यज्य भगवन्तं नारायणमेव उपाश्रयते लक्ष्मीः इति वर्तते। तदनुसारेण श्रियः पतिः अयं जातः इति कृत्वा श्रीपतिः इत्युच्यते। श्रीपतये नमः। श्रीमतां वरः इति तदनन्तरं श्रीशब्दस्तु पूर्ववदेव श्रीः अस्य अस्ति इति श्रीमान् श्रीमान् श्रीमन्तौ श्रीमन्तः श्रीः ऐश्वर्यं येषां वर्तते ते श्रीमन्तः इति बहुवचनान्तं कर्तव्यं। श्रीः येषाम् अस्ति ते श्रीमन्तः श्रीमतां पतिः श्रीमतां वरः श्रीमतां मध्ये सर्वापेक्षया उत्कृष्टः। श्रीमन्तः तारतम्ययुक्ताः भवन्ति। इहैव अनेके श्रीमन्तः भूमौ दृश्यन्ते। तेषामपि उच्चावचभावो वर्तते। कस्यचिदपेक्षया अन्यस्तु तदपेक्षया श्रीमान् तदपेक्षया अन्यः इति भवति। एवञ्च देवाः वर्तन्ते, देवेन्द्रः वर्तते इत्येवं रीत्या अस्मिन् ब्रह्माण्डे श्रीमन्तः अनेके इहलोके वा परलोके वा उपलभ्यन्ते, पुराणकथासु च श्रूयन्ते। तेषां सर्वेषामपि अपेक्षया साक्षात् परमेश्वरः श्रीमतां वरः उत्कृष्टः इत्यभिप्रायेण इदं नाम श्रीमतां वराय नमः इति प्रयोक्तव्यम्।